ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक्
योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके
दधाति यः कवे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा
सर्वाङ्गो सकलेश्वरः सुव्यवक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके ददाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके ददाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके ददाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत्। शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः
स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः
जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। ॐ समस्वमुनिशार्दूलो सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रगिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिनमणिः पातु स्वरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दोपभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गौ सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुनातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।